ॐ गणानां त्वा गणपतिपुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशु नोतिभिः सेदसादनं प्रणो देवि सरस्वती वाजे भर्वाजिनीवदे गणेशाय नमः सरस्वती नमः श्रीगुरुभ्यो नमः हरिः ओ ॐ सहनाववधो सहनौ भुनत्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्युषावहै ॐ शान्ति शान्ति शान्तिः गुरोर्ब्रह्मा गुरोर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात्परब्रह्मा तस्मै श्रीगुरवे नमः अथ नवमोऽध्यायः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु दे जय नारायणि नमोस्तु दे जय नारायणि नमोस्तु दे ॐ शान्ति शान्ति शान्तिः अथ नवमोऽध्यायः निशुम्भवतः

निशुम्बश्चा हतेष्वन्येषु चाहवे महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोधा मुख्यया सुरसेनया तस्याग्रतस्तदा पृष्टे पार्श्वयोश्चा महासुराः सन्दष्टौष्टपुडा हन्दं आजगाममहावीर्या आचगामहावीर्या शुम्भोबा निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मादृभिः ततो युद्धमदीवा युद्धमदीवासि देव्या शुम्भनिशुम्भयो शरवर्षमदीवोऽग्रं मेघयोरिव वर्ष वर्षदो शिच्छेदांस्तां शरां स्थाभ्यां स्वशरोत्करैः ताडयामासजाङ्गेषु शस्त्रौखै शस्त्रौखै असुरेश्वरौ निशुम्भो निषिदं खड्गं चर्मजादाय सुप्रभम् अताडयन् मूर्धनि सिंहं देव्यावाहनमुत्तमं ताडि देवाहने देवी क्षुरप्रेणासिमुत्तमं निशुम्भस्याशु चिच्छेद चर्म चापिष्टचन्द्रकं छिन्ने चर्मणि खड्गेन च शक्तिं चिक्षेपुसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुहा चक्रेणाभिमुखागता कोपात्मादौ निशुम्भोधा शूलं जग्राह दानवः आयान्दामुष्टिपादेन देवी तच्चाप्यचूर्णयद् आविद्यादगदां सोऽपि चिक्षेप चण्डिकां प्रदी सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशु तमायान्दम् दैत्यपुङ्गवम् आहत्य देवि बाणौखैर् अपादयदूतले तस्मन्निपदिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संकृत्थप्रयुधुमम्बिकात्युच्चैर्गृहीतपरमायुधै भुजैरष्टाभिरदुलै व्याप्या शेषम्बभौ नभः तमायान्दम् समालोक्य देवी शङ्खमवादयद ज्या शब्दं चापि धनुषश्च धनुषश्चकारातीव दुःसहं पूद पूरयामास कुभो निज च समस्तदैत्यसैन्यानां ते तेजोवधविधायिना तदसिंहो महानाद्यै स्याजिते ततःकाले समुत्पत्त्या अदाडयद कराभ्यां तन्निनादेन प्राक्स्वने प्राक्स्वनास्ते तिरोहिताः अट्टाटः समशिवं शिवदूदीचकारः तैशब्दैर् असुरास्त्रेषु शुम्भकोपम् परं ययौ दुरात्मतिष्ठाद्य तदा जयेत्यभिहितं देवैराकाशसंस्थितै शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालादिभीषणा यान्ति पन्निकूडाभा सा निरस्तामहोल्कया सिंहनादेन शुम्भस्या व्याप्तं लोकत्रयान्तरं निर्घादनिस्वने स्वनो घोरे विधवान् अवनीपदे शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वरशुरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका कृथा शूलेनापि जघानतं स तदाभिघदो भूमौ मूर्छितो निपादि निपपादः ചയുധേന ഗിതിജ് ചാദയാമാസ ചോ ഭഗവതി കൃത്ഥ ദുർഗ ദുർഗാത്തിനശിനിദാ ചക്രാ स्वशरैः सायकांश्च शुम्भो वेगेन गदामादाय गे चण्डिगाम् अप्यथा वद वै हन्धुं समावृताः तस्यापतये वा गदां चिच्छेदचण्डिगा खड्गेन चिद धारेण स समाददे शूलहस्तं समायान्तं निशुम्भम् अमरार्दनम् हृदिव्यातशूलेन वेगविधेन चण्डिका भिन्नस्य तस्य शूलेन हृदया निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्तदः प्रहस्य स्वनवत्तदः तदो स शिरचिच्छेदखड्गेन तदोदुवीसिंहश्चखा तदसिंहश्चखाक्षुण्डशिरोधरांस्तदा काली शिवदूती तथा परान् कौमारीशक्तिनिर्भिन्नान् केचिन्नेश्वरमहासुराः ब्रह्माणि मन्त्रपूतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना ण्डखादेन केचूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रिहस्ताग्रं विमुक्तेन हस्ताग्रविमुक्तेन तथा परे केचिद्विने शुरसुराः केचिन्नष्टा महाहवाद पक्षिताश्चापरे काळी शिवदूती ൃഗാധിപൈ ശ്രീമാർക്കുരാണേ സാവർകേ മന്യോന്ദ്രേ ദീ മഹാത്മ്യശുഭവധോ നമ നവമോധ്യോധ്യും ഋഷിരുവാച നിശുഭം നിഖതം ദൃഷ്ട हन्यमानं बलं चैव शुम्भक्रुद्धे ब्रवीद्वचाले वा दुष्टे त्वं मा दुर्गे गर्वमावहान्या सा बलमाश्रित्य मिथ्यस्य यादिमानिनी देवि वाचायै एकैवाहं जगत्यत्रा द्वितीया काममापरा पश्यैदा दुष्टमय्येव विशद्यो मा ततः समस्तास्ता देव्या ब्रह्माणि प्रमुखालयं दस्या देव्यास्तनौ जग्मुसी तदाम्बिगा देविवाजा अहं विभूत्यहुभिरिहूपैर्यदास्तिदा तत्सहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भवार्षुवाजा तदस्प्रवृदे युद्धं देव्याः शुम्भस्य पोचोभयाः पश्यतां सर्वदेवानाम असु पश्यतां सर्वदेवानाम् असुराणां च दारुणं शतवर्षैः शरवर्षैश्चिदैश्चत्रैस्तथास्त्रैश्चैव दारुणै सायुर युद्धमधु अभूतभौय सर्वलोकभयंकरं दिव्याण्यस्त्राणि सदशोमुजेयाना अन्यथांपिगा बभञ्जलीलयैवोग्रा हुंगारोच्चारणादिभिः दिव्यं वर्षसहस्रं तु गदामासि दिशाम् प्रदे इमानस्तास्तथो देवा हर्षयस्य बภาसिरे चस्येवम विधम् इत्थं प्रागासीत् भविता न च तदशरेवी आचादयदः सोऽसुरः सापि तत् कुपिता देवि छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमधादते दते चिच्छेद देवि चक्रेण तामप्यस्य करे स्थितां तदः शतश्चन्द्रम् शतच्चन्द्रं जानमद् दे देवी दैत्यानामधिपेश्वरः तस्यापदये वाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैर् शीतैर्बाणैश्चर्मचार्करामलम् अश्वांसा पादयामासारथं सारथिना सह हदाश्वथ तदा दैत्यैश्चिन्न धन्वा विसारधिः जग्राहमुद्गरं घोरमम्बिगा निधनोन्य चिच्छेदापतत् तस्यामुद्गरं निशितैशरैः तथापि सोभ्यस्तावतां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामासा हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तले नोरस्य ताडयद दा, तलप्रहाराभिहदो निप निपपादमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवी गगनमास्थितः तत्राभि स निराधारा युधे तेन चण्डिगा नियुद्धं घे तदा दैत्यश्चण्डिगा च परस्परं चक्रदुष्प्रथमं युद्धं मुनिविस्मयकारकं तदो नियुद्धं सुजिरं कृत्वा तेनां विकासः उत्पात्य भ्रामयामासा चिक्षे बद्धरणीधले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगदः दुष्टात्मा चण्डिका निधनेच्छया तमायान्दम् ततो देवी सर्वदैत्यजनेश्वरं जगत्यामासा हित्वा वक्षसि सगदासु पबादूर्व्यां देवी शूलाग्रविक्षदः चालयन् सकलां पृथ्वीं साप्सिद्वीपां सपर्वतां ततः प्रसन्नं ततः प्रसन्नमखिलं हदे तस्मिन् दुरात्मनि जगत्स्वास्थ्यमदीवा निर्मलं चा भवन्नभः उत्पादमेघा सोल्काये शमं ययुः सरिदो मार्गवाहिन्यस्तथा संस्तत्रपादिते ततो देवगिणाः सर्वे हर्षनिर्भरमानसाः बभूवर्निहदे तस्मिन् गन्धर्वा जगुः अवादयम् तथैवान्ये

तत्सर्वं क्षम्यतां देवा नारायण नमस्तु दे विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि शमस्व सा ईश्वर अपराधसहस्राणि मा मत्वा शमस्व सा ईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरा रक्ष रक्षसा ईश्वरा रक्ष रक्षरक्षसा ईश्वरा हरिः ओं दत्सश्री साईश्वरार्पणमस्तु स्वस्तिप्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महीमहिषा गोब्राह्मणेभ्य शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम्बरस्मै नारायणाय यदि समर्पयामि जगदम्बिकाय समर्पयामि सदाशिवाय समर्पयामि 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 सर्वं समर्पयामि ओम शांति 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 ही